मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि व्रजेन्द्रभानुनन्दिनि व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरी वितानमण्डपं स्थिते प्रवालबालपल्लव प्रभारूढाधिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलं प्रसङ्गभङ्गगुरभ्रुवा सविभ्रम समभ्रम दृगन्तबाणपातने निरन्तरं वशीकृतं प्रतीतनन्दनन्दने कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। तडितुवर्णचम्पकं प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्तसञ्चरच्चकोरसावलोचने कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविशालपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। अशोकहावभावधीरहीरहारभूषिते प्रभूतसातकुम्भकुम्भकुम्भिकुम्भसुस्तनी प्रशस्तनन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। मृणालवालवल्लरी तरङ्गरङ्गदौलते तलाग्रलास्यलोलनीललोचनावलोकने ललल्लुलन्निलन्मनोज्ञमुग्धमोहिनाश्रिते कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। सुवर्णमल्लिकाञ्चित त्रिरेखकाम्बुकण्ठगे त्रिशूलमण्डलीगुणतिरत्नदीप्तदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमान पुष्पमेखलागुडे प्रसन्नरत्नकिङ्किणी कपालमध्यमञ्जुले करीन्द्रशुण्डदण्डिकावरोहशोभगोरुके कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। अनेकमन्त्रनादमञ्जुनूपुरारवस्खलसमाजराजहंसवंशनिकडातिगौरवे विलोलहेमवल्लरी विडम्बिचारुचङ्क्रमे कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते महीद्रिजा पुलोमजा विरिञ्जजावरप्रदे अपारसिद्धिरिद्धिदिग्धसत्पताङ्गुलीनखे कदा करिष्यसि हमा कृपाकटाक्षभाजनम्। मखेश्वरी क्रियेश्वरी स्वदेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते। इति मम दुवस्तव निशम्य भानुनन्दिनी करोतु सन्ततं जनं कृपाकटाक्षभाजनं। भवेत् दैव सञ्जितं त्रिरूपकर्मनाशनं लभेत् तदा व्रजेन्द्रशुनुमण्डलं प्रवेशनं। रकाय च सीताष्टम्या दशाम्य च विशुद्धधि एकादशा त्रयोदशा च पर्षदाकद। सुधी राकायं च सीताष्टम्या दशम्या च विशुदधि एकदश्या त्रयोदश्या य पठे साधकं सुधी ययं कामयते कामं तं तमाप्रोक्ति साधकं राधा कृपा कटाक्षेण भक्तिस्याय प्रेमलक्षणा उरुदग्ने नाभिदग्ने हृदग्ने कण्ठदग्धके राधाकुण्डजले स्थिता य पठेत् साधकं सतं तस्य सर्वार्थसिद्धि स्याद् वाक्सामर्थ्य तथा लभे ऐश्वर्य च लभे साक्षाद्य दशा पश्यति राधिकां तेन शतक्षणादेव तुष्टा दत्ते महावरं येन पश्यति नेत्राभ्या तत्प्रिय श्याम सुन्दरं नित्यलीला प्रवेशं च ददाति श्रीव्रजाधिप अतं परतरं प्रार्थ्य वैष्णवस्य न विद्यते। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि व्रजेन्द्रभानुनन्दिनि व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि हमा कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपं स्थिते प्रवालबालपल्लव प्रभारूढाधिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि हमा कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलं प्रसङ्गभङ्गगुरभ्रुवा सविभ्रम दृगन्तबाणपातने निरन्तरं वशीकृतं प्रतीतनन्दनन्दने कदा करिष्यसि हमा कृपाकटाक्षभाजनं तडितुवर्णचम्पकं प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्तसञ्चरच्चकोरसावलोचने कदा करिष्यसि हमा कृपाकटाक्षभाजनं मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविशालपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि हमा कृपाकटाक्षभाजनम् अशोकहावभावधीरहीरहारभूषिते प्रभूतसात कुम्भ कुम्भ कुम्भि कुम्भ सुस्तनी प्रशस्तनन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि हमा कृपाकटाक्षभाजनं मृणालवालवल्लरी तरङ्गरङ्गदौलते तलाग्रलास्यलोलनीललोचनावलोकने ललल्लुलन्निलन्मनोज्ञमुग्धमोहिनाश्रिते कदा करिष्यसि हमा कृपाकटाक्षभाजनं सुवर्णमल्लिकाञ्चित त्रिरेखकाम्बुकण्ठगे त्रिशूलमण्डलीगुणतिरत्नदीप्तदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि हमा कृपाकटाक्षभाजनं नितम्बबिम्बलम्बमान पुष्पमेखलागुडे प्रसन्नरत्नकिङ्किणी कपालमध्यमञ्जुले करीन्द्रशुण्डदण्डिकावरोहशोभगोरुके कदा करिष्यसि हमा कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्थल। समाजमङ्गलमण्डित। राज हंस वंश निकडाति गौरवे विलोल हेम वल्लरी विडम्बि चारु चंक्रमे कदा करिष्यसि हमा कृपा कटाक्ष भाजनम् अनंत कोटि विष्णुलोक नम्र पद्मजार्चिते महीद्रिजा पुलोमजा विरिञ्ज जावर प्रदे अपार सिद्धि रिद्धि दिग्ध सत्पतांगुली नखे कदा करिष्यसि हमा कृपा कटाक्ष भाजनम् मखेश्वरी क्रियेश्वरी स्वदेश्वरी सुरेश्वरी त्रिवेद भारतीश्वरी प्रमाण शासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोद काननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्री राधिके नमोस्तुते। इति मम दुवस्तव निशम्य भानुनन्दिनी करोतु सन्ततं जनं कृपा कटाक्ष भाजनं भवेत् दैव संजितं त्रिरूप कर्मनाशनं लभेत् तदा ब्रजेन्द्र शुनु मण्डलं प्रवेशनं रकाय च सीताष्टम्या दशाम्य च विशुद्धधि एकादशा त्रयोदशा च पर्षदाकदसुधि राकायं च सीताष्टम्या दशम्या च विशुद्धधि एकदश्या त्रयोदश्या य पठे साधकं सुधि ययं कामयते कामं तं तमाप्रोक्ति साधकं राधा कृपा कटाक्षेण भक्ति स्याय प्रेमलक्षणा उरुदग्ने नाभिदग्ने हृदग्ने कण्ठदग्धके राधा कुण्डजले स्थिता य पठेत् साधकं सतम् तस्य सर्वार्थसिद्धि स्याद् वाक्सामर्थ्य तथा लभेत् ऐश्वर्य च लभेत् साक्षाद्य दशा पश्यति राधिकां तेन शतक्षणादेव तुष्टा दत्ते महावरं येन पश्यति नेत्राभ्या तत्प्रिय श्याम सुन्दरं नित्यलीला प्रवेशं च ददाति श्रीव्रजाधिप अतं परतरं प्रार्थ्य वैष्णवस्य न विद्यते।